सर्वेषां स्वयमित्याख्ये पाठ्यक्रमे पुनरपि स्वागतम्। इतः पूर्वं वृत्तेः यत् त्रैविध्यं शास्त्रकृद्भिः परिकल्पितं शक्तिः लक्षणा व्यञ्जना इति, तत्र शक्तिपदार्थः इतः पूर्वं पाठेषु अस्माभिः निरूपितः। इतः परं लक्षणापदार्थः कः इति शास्त्रे कथंकारं लक्षणापदार्थः विवृतौ वर्तते इति तत्र वैयाकरणानां कः आशयः इति वयम् अस्मिन् पाठे अस्मिन् सप्ताहे वयं लक्षणाविचारम् आश्रित्य अत्र विचारं प्रतुष्टुषामः। अद्य लक्षणापदार्थः कः, तत्र लक्षणाभेदाः के, का नाम गौणीलक्षणा, का नाम शुद्धा लक्षणा, जहत्स्वार्था का, अजहत्स्वार्था का, तत्र लक्षणायाः पञ्च निमित्तानि कानि इति एतान् विषयान् समाकलय्य अत्र वयम् इदं व्याख्यानं कुर्मः। तत्र लक्षणापदार्थः कः इति चेत् नैयायिकास्तावत् स्वशक्यसम्बन्धो लक्षणा इति लक्षणायाः इत्थं लक्षणं प्रतिपादयन्ति। स्वशक्यसम्बन्धः, अत्र स्वशब्देन शक्तेः आश्रयभूतं यत् पदं तद् अत्र अभिधीयते। एवं स्व नाम पदं शक्तेः यः अर्थः, शक्त्या उपस्थापितः यः अर्थः, सः अत्र शक्यशब्देन उच्यते। एवं च स्वशक्यसम्बन्धः अर्थात् पदेन उपस्थापितः यः अर्थः, तेन अर्थेन सम्बन्धः यस्य, स एव पदार्थः लक्षणापदार्थः इति उच्यते। स्वं नाम पदं, पदेन उपस्थापितः अर्थः, तेन अर्थेन यस्य सम्बन्धो वर्तते, स सम्बन्धविशेष एव लक्षणा। अतः नैयायिकानां लक्षणायाः लक्षणम् इत्थम् उच्यते, स्वशक्यसम्बन्धो लक्षणा। यथा सम्बन्धः तावत् सामीप्यसम्बन्धो भवितुमर्हति, सादृश्यसम्बन्धो भवितुमर्हति इति सम्बन्धानां विषयेपि महती चर्चा अग्रे क्रियते। तत्र तावत् यथा उदाहरणम् एकं यदि वयं पश्यामः, तत्र गङ्गायां घोषः इति प्रसिद्धम् उदाहरणं लक्षणायाः। तत्र स्वम् इति पदेन गङ्गा इति पदं, तेन उपस्थापितः अर्थः स्वशक्य नाम, तेन उपस्थापितः अर्थः, स अर्थः जलप्रवाहविशेष, तेन अर्थेन सम्बन्धः यस्य, नाम जलप्रवाहेण गङ्गापदेन उपस्थापितः अर्थः जलप्रवाहविशेषः, तेन जलप्रवाहविशेषेण यतोहि घोषनामकः ग्रामः न भवति, स अर्थः बाधितो भवति, तदानीं तेन सम्बन्धः यस्य पदस्य, तेन पदेन सम्बन्धः यस्य पदस्य, स तदेव लक्षणा इति उच्यते। एवं च स्वं नाम गङ्गा, तेन उपस्थापितः अर्थः जलप्रवाह, जलप्रवाहेण सम्बन्धः तीरम् इति अर्थः। एवं च गङ्गापदेन अत्र तीरम् इति अर्थः अवगम्यते। एवं च तीरे घोषः इति एवम् अन्वयः तत्र क्रियते। तत्र इत्थं ग्रन्थे तावत् नागेशेन उच्यते, स्वशक्यसम्बन्धः स्वस्य स्वसम्बन्धस्य शक्यस्य शक्ति उपस्थापितार्थस्य सम्बन्धः। स सम्बन्धः कीदृशो नाम सामीप्य सादृश्य समवाय वैपरीत्य क्रियायोगादि कश्चन यथा योग्यः सम्बन्धः यत्र भवति, स सम्बन्ध एव लक्षणापदार्थः इति उच्यते। लक्षणावृत्तिविषये इत्थं नैयायिकाः अभिप्रयन्ति, स्वशक्यसम्बन्धो लक्षणा इति। सा च लक्षणा द्विविधा भवति। शास्त्रे सा च लक्षणा द्विविधा भवति। यतोहि स्वशक्यसम्बन्धः लक्षणा इत्युच्यते। एवं च सम्बन्धः अनेकप्रकारकः। तत्र गौणी लक्षणायाः किं लक्षणम् इति चेत्, स्वनिरूपित सादृश्याधिकरणत्वसम्बन्धेन शक्यसम्बन्ध्यर्थ प्रतिपादिका गौणी
इति उच्यते। अर्थात् स्वनिरूपित अर्थेन सह सादृश्याधिकरणत्वसम्बन्धः यस्य अस्ति। अर्थात् सादृश्यसम्बन्धनिरूपिका या भवति या भवति सा लक्षणा इत्युच्यते, सा गौणिलक्षणा इत्युच्यते। यथा सिंहो माणवकः। अत्र सादृश्यं क्रौर्यत्वेनापि अङ्गीकर्तुं शक्यते, मान्द्यत्वेनापि अङ्गीकर्तुं शक्यते, सुष्ठुत्वेनापि अङ्गीकर्तुं शक्यते। अत्र उदाहरणं तावत् सिंहो माणवकः इति। अत्र सिंहशब्दस्य यत् पराक्रमं, यत् शौर्यं तत् माणवकेऽपि दृश्यते। एवं च सिंहशब्देन अत्र माणवक इति अर्थः उपतिष्ठते। एवं च सिंहशब्दे माणवकार्थकत्वं कथम् उपतिष्ठते नाम लक्षणाय उपतिष्ठते। सा च लक्षणा कीदृशी लक्षणा नाम अत्र सादृश्यसम्बन्धेन, यथा शौर्यं सिंहस्य तथैव शौर्यम् अस्य माणवकस्य इति कृत्वा अत्र सादृश्यसम्बन्धेन अयमर्थः उपतिष्ठते इति कृत्वा इयं लक्षणा गौणिलक्षणा। एवं च सिंहः अयं सिंहो वर्तते इत्युक्ते अयं माणवकः सिंहः। एवं च माणवके सिंहत्वारोपः यः स सिंहत्वारोपेव अत्र गौणिलक्षणा इत्युच्यते। यथा मूले नागेशेन उच्यते अत्र हि सिंहपदस्य शक्यार्थो मृगेन्द्रः। सिंहपदेन मृगेन्द्रः अथवा पशुविशेषः इति उच्यते। अत्र स्वपदेन पदमेवाभिप्रेतं। सिंहे ये शौर्यादयः गुणाः विद्यन्ते तत्सदृशा एव शौर्यादयः गुणाः माणवकेऽपि सन्ति। अतः गुणसादृश्यात्, शौर्यादिगुणसादृश्यात् अत्र माणवकेऽपि सिंह इति पदप्रयोगो भवति। स च पदप्रयोग लक्षणया एव भवति। सा च लक्षणा अत्र गौणिलक्षणा। गौणिलक्षणायाः इदं लक्षणं यत्र सादृश्यसम्बन्धेन अर्थः उपस्थाप्यते तत्र गौणिलक्षणा अङ्गीक्रियते। अतो अत्र माणवके सिंहनिरूपितसादृश्यमस्ति, तत् सादृश्याधिकरणं माणवकः। अतः एतादृशसादृश्याधिकरणत्वरूपसम्बन्धेन माणवकस्य अर्थबोधो लक्षणया एव भवति इति। एवं च यत्र सादृश्यसम्बन्धेन यत्र अर्थबोधः भवति सा गौणिलक्षणा इत्युच्यते। अपरा शुद्धा लक्षणा इति। शुद्धा लक्षणायाः किं लक्षणम् इत्युक्ते तदतिरिक्तसम्बन्धेन शक्यसम्बन्ध्यर्थप्रतिपादिका शुद्धा इत्युक्ते सादृश्यसम्बन्ध अतिरिक्तसम्बन्धेन, सादृश्यसम्बन्धं त्यक्त्वा सादृश्यसम्बन्धं विहाय अन्यैः सम्बन्धैः यत्र अर्थः उपस्थाप्यते सा लक्षणा शुद्धा लक्षणा इत्युच्यते। तदतिरिक्तसम्बन्धेन शक्यसम्बन्ध्यर्थप्रतिपादिका शुद्धा। यथा आयुर्घृतम् इति उदाहरणं दत्तम्। आयुः घृतम् इत्युक्ते, आयुः घृतम् इत्युक्ते घृते आयुर्वृद्धिः भवति इति कृत्वा अत्र घृतस्य आयुर्वृद्धिकारणत्वेन कार्यकारणभावसम्बन्धः अस्ति। आयुषः घृतेन सह कार्यकारणभावसम्बन्धः अस्ति इति कृत्वा कार्यकारणभावः न सादृश्यसम्बन्धः इति कृत्वा स सम्बन्धः भिन्न एव इति कृत्वा अत्र घृतम् आयुः घृतमिति कथनेन आयुः इत्यस्यापि बोधः भवति इति। तत्र कार्यकारणसम्बन्धमेव कारणमिति कृत्वा घृतशब्दः तत्सम्बन्ध आयुषं लक्षणया बोधयति। एवं च घृतं वदामः चेत् तत्सम्बन्धम् आयुषम् इति पदं सः बोधयति। कथं बोधयति इत्युक्ते लक्षणया बोधयति। एवं च अत्र तद् व्यतिरिक्तसम्बन्धेन अत्र अर्थः उपस्थाप्यते, सादृश्यसम्बन्धव्यतिरिक्तसम्बन्धेन अर्थः उपस्थाप्यते इति कृत्वा इयं लक्षणा शुद्धा लक्षणा इत्युच्यते। प्रकारान्तरेण इयं लक्षणा इतोपि द्विविधा परिकल्पिता शास्त्रकृद्भिः। यथा मूले नागेशेन उच्यते प्रकारान्तरेणापि सा द्विविधा अजहत्स्वार्था जहत्स्वार्था इति। अजहत्स्वार्था नाम यत्र अवयवपदानि तत्र वाक्ये स्थितानि पदानि यत्र स्वार्थं न त्यजन्ति, न जहति पदानि स्वार्थं
सा अजहत् स्वार्था। यत्र तु पदानि स्वार्थं जहति तदानीं सा जहत् स्वार्था इत्युच्यते। उदाहरणेन वयम् अत्र विचारयामः। अजहत् स्वार्था नाम स्वार्थसम्बलितपरार्थाविधायिका, नाम यत्र स्वार्थं न त्यजति, अर्थात तत्र ये अवयवाः सन्ति, यानि पदानि सन्ति, तानि पदानि स्वार्थं न त्यजन्ति। स्वस्य यः अर्थः तमर्थं ते न त्यजन्ति। एवं च स्वार्थसम्बलितपरार्थाविधायक, स्वार्थेन सह स्वोपस्थापितेन अर्थेन सह अन्यस्य कस्यचित् विशेषस्य अर्थस्यापि यया उपस्थितिः सा अजहत् स्वार्था इत्युच्यते। यथा उदाहरणं तत्र शास्त्रे दृश्यते। छत्रिणो यान्ति कुन्तान् प्रवेशय यष्टीः प्रवेशय काकेभ्यो दधिरक्षताम् इति। अत्र पश्यन्तु, छत्रिणो यान्ति, छत्रिणो यान्ति नाम छत्रमस्य अस्ति इति छत्री। एवं च छत्रिणो यान्ति नाम छत्राणि तु स्वयं न यान्ति। एवं च छत्रधारी पुरुषाः ये सन्ति अत्र सन्ति। एवं च छत्रशब्दः अत्र न स्वार्थं जहाति, छत्रम् इत्यपि अर्थः तत्र अङ्गीक्रियते। एवं च छत्रं यः धरति, यः धारयति यः पुरुषः, स पुरुषः अत्र बोध्यते लक्षणया। एवं च स्वार्थसम्बलितपरार्थाविधायिका अजहत् स्वार्था, स्वार्थमपि न जहाति अपि तु परार्थमपि अभिधत्ते इति कृत्वा स्वार्थसम्बलितपरार्थाविधायिका छत्रिणो यान्ति। कुन्तान् प्रवेशय, कुन्तान् नाम कुन्त नाम शस्त्रविशेषः। कुन्तान् प्रवेशः नाम शस्त्रं प्रवेशय इत्यर्थः। परन्तु शस्त्रप्रवेशनेन कः लाभः अथवा किं तात्पर्यं स्यात् इति चेत् तत्र कुन्तशब्देन कुन्तधारी पुरुषं प्रवेशय इत्यर्थः। एवं च कुन्तशब्दस्य स्वस्य अर्थोऽपि तत्र तिष्ठति, तेन सह पुरुषविशेषस्यापि अर्थस्य अङ्गीकारः तत्र अस्ति। एवं च कुन्तान् प्रवेशयो नाम कुन्तधारी पुरुषान् प्रवेशय इत्यर्थः। एवं च अत्र स्वार्थम् अविहाय, स्वार्थं न त्यक्त्वा पुनः परार्थस्य अविधानम् अत्र भवति इति कृत्वा इयम् अजहत् स्वार्था वृत्तिः इति उच्यते। तथैव यष्टिः प्रवेशय, यष्टि नाम लगुडविशेषः, दण्डविशेषः। तं प्रवेशय नाम इदानीं लगुडं वा दण्डप्रवेशनस्य किं तात्पर्यम् अथवा कः अर्थः स्यात् इति चेत् यष्टिधारिणं पुरुषं प्रवेशय इत्यर्थः। एवं च यष्टिशब्दोऽपि तत्र तिष्ठति, तेन सह तत् संवलितः यः पुरुषः तस्यापि अत्र प्रवेशनक्रियया तस्यापि ग्रहणं भवति इति कृत्वा अत्र स्वार्थमपि न जहाति परार्थमपि अभिधत्ते इति कृत्वा अजहत् स्वार्था वृत्तिः। एवं च काकेभ्यो दधिरक्षताम् इति अपरम् उदाहरणं शास्त्रे परमलघुमञ्जूषायां ग्रन्थेऽपि दृश्यते। काकेभ्यो दधिरक्षतां नाम इदानीं दधि क्वचित् स्थापितमस्ति, इदानीं कदाचित् काकः आगत्य दधि खादति इति कृत्वा काकेभ्यो दधिरक्षताम् इति पिता पुत्रं निर्दिशति। इदानीं काकेभ्यो दधिरक्षताम् इत्युक्ते केवलं काकः आगच्छति चेत् एव खलु, काकात् एव खलु सः दधि रक्षति वा, अथवा यदि बिडालोपि आयाति अथवा श्वापि आगच्छति चेत् तस्मादपि सः दधि रक्षेत् इति चेत् अत्र काकपदेन दध्युपघातकाः ये केऽपि भवन्ति तेषां सर्वेषामपि ग्रहणं काकशब्देन भवति। एवं च काकस्यापि ग्रहणं सम्भवति, तेन सह अन्येषामपि ग्रहणं सम्भवति। एवं च स्वार्थसम्मलितः अर्थः परार्थाभिधायकत्वं च यत्र भवति सा अजहत् स्वार्थावृत्तिः भवति। अतः मूले उच्यते तत्र छत्रिणो यान्ति कुन्तान् प्रवेशय यष्टिः प्रवेशय काकेभ्यो दधिरक्षताम् इत्यादौ छत्रिसहित सेना कुन्त अस्त्र सहित पुरुष यष्टि सहित पुरुष काकसहित सर्वदध्युपघातक बोधः। नाम तेन तेषां ये शब्दाः तत्र प्रयुक्ताः तेषां तु तत्र उपस्थितिरस्ति एव, तेन सह अन्यस्यापि अर्थस्य उपस्थितिः तत्र भवति। सा लक्षणा अजहत् स्वार्था लक्षणा इत्युच्यते। अपरा लक्षणा तावत् जहत् स्वार्था लक्षणा इति।
जहत् स्वार्था नाम यत्र स्वार्थं पदानि त्यजन्ति, स्वार्थं जहति, जहति नाम त्यजन्ति इत्यर्थः, ओहाक् त्यागे इति धातु। एवं च स्वार्थं यत्र त्यजन्ति पदानि तत्र जहत् स्वार्था लक्षणा इत्युच्यते। यथा तस्य लक्षणम् इत्थं लक्षितं नागेशभट्टेन, स्वार्थ परित्यागेन इतरार्थाभिधायिका अन्त्या, अन्त्या नाम जहत् स्वार्था लक्षणा। स्वार्थ परित्यागेन तत्र स्वार्थस्य समूलस्यापि परित्यागः अपरस्य कस्यचित् अर्थस्य आधानं यत्र भवति सा जहत् स्वार्था लक्षणा इत्युच्यते। तत्परित्यागश्च शक्यार्थस्य लक्ष्यार्थ अन्वयिना अनन्वयित्वं, नाम शक्यार्थस्य तत्र अन्वयः न संभवति इति कृत्वा लक्ष्यार्थेन तावत् तत्र अन्वयः परिकल्पनीयः। एवं च शक्यार्थस्य लक्ष्यार्थस्य अन्वयिना सह अनन्वयित्वं, लक्ष्यार्थस्य अनन्वयित्वात् तत्र तादृशी लक्षणा अंगीक्रियते। यथा उदाहरणं तत्र उच्यते, गां वाहिकं पाठय। गां वाहिकं पाठय इत्युक्ते इदानीं वाहिकशब्दस्य गां पाठय इत्युक्ते तत्र गोः पाठः कदाचित् न सम्भवति, गां कथञ्चिदपि पाठयितुं न शक्यते इति कृत्वा अत्र गोसदृशलक्षणा इत्युक्ते गवि यादृशं मान्द्यम् अस्ति तादृशं मान्द्यं वाहिकं भवान् पाठय इत्युक्ते मन्दः अयं मन्दमतिरयं, यथा गौः मन्दा भवति, मन्दः भवति, तथैव अयमपि वाहिकः मन्दः भवति, तं पाठय इत्युक्ते इदानीम् अत्र गौशब्देन वाहिकः इत्यर्थः लक्ष्यते। कथं लक्ष्यते नाम इत्युक्ते पाठस्य तत्र अन्वयः न सम्भवति इति कृत्वा शक्यार्थस्य अनन्वयित्वात् लक्ष्यार्थेन तावत् गौशब्दस्य वाहिकार्थे लक्षणा क्रियते। एवं च अत्र गौशब्दः वाहिकं बोधयति इति कृत्वा गौशब्दः स्वार्थं सम्पूर्णतया जहाति, एवं च वाहिकार्थम् आदधाति इति कृत्वा इयं लक्षणा जहत्स्वार्था लक्षणा इत्युच्यते। एवं प्रकारेण आदौ लक्षणायाः द्वैविध्यं, गौणी शुद्धा इति, प्रकारान्तरेण च इयं लक्षणा अपि द्विविधा, अजहत्स्वार्था जहत्स्वार्था इति। इयं च लक्षणा तावत् तात्स्थ्यात् ताद्धर्म्यात् इति निमित्ता नैमित्तिका इयं भवति लक्षणा, कञ्चित् निमित्तम् आश्रित्य लक्षणा भवति। तेषां निमित्तानाम् अत्र सङ्ग्रहः शास्त्रकृद्भिः उपस्थाप्यते। सा च लक्षणा तात्स्थ्याति निमित्तिका इति, तात्स्थ्यात् तथैव ताद्धर्म्यात् तत्सामीप्यात् तथैव च तत्साहचर्यात् तादर्थ्यात् ज्ञेया वै लक्षणा बुधैः। नाम एतैः निमित्तैः लक्षणा तावत् क्रियते। तात्स्थ्यात् तत्र स्थितः तत्स्थः, तत्स्थस्य भावः तात्स्थ्यं, तस्मात् तात्स्थ्यात् नाम तत्र स्थितः इत्यर्थः। तत्र स्थितस्य अर्थस्य अत्र ग्रहणं। यथा मञ्चाः हसन्ति, इदानीं मञ्चाः हसन्ति नाम मञ्चः कथं हसितुं प्रभवति, एवं च मञ्चे ये तिष्ठन्ति ते अत्र हसन्ति इत्यर्थः। एवं च मञ्चः इति पदं मञ्चस्थं लक्षयति। एवं च कथं इत्युक्ते तात्स्थ्यं मञ्चे स्थितम् अर्थं द्योतयति। एवं च मञ्चाः हसन्ति नाम मञ्चस्थाः हसन्ति। एवं च अत्र निमित्तं नाम तात्स्थ्यं, तत्र स्थितं, तत्र यः स्थितः स एव अत्र निमित्तभूतः। ग्रामः पलायितः, सम्पूर्णोऽपि ग्रामः पलायितः, तत्र अग्निः प्रसृतः, अतः सम्पूर्णोऽपि ग्रामः पलायितः इति भाषायाम् अस्माभिः उच्यते। ग्रामः कथं पलायितुं शक्यते, ग्रामेण कथं पलायितुं शक्यते इति चेत् ग्राम नाम ग्रामस्थः अथवा ग्रामस्थाः ये नराः सन्ति ते सर्वेपि पलायिताः इत्यर्थः। एवं च ग्रामशब्दः अत्र ग्रामस्थं निर्दिशति। एवं च अत्र लक्षणायाः किं निमित्तम् इत्युक्ते तात्स्थ्यं तत्स्थं निमित्तम्। अत्र हि हसनं पलायनं च सचेतनधर्मः। हसनमपि सचेतनस्य सम्भवति,
अथवा पलायनमपि सचेतनः कश्चिदेव पलायितुं शक्नोति इति कृत्वा हसनं पलायनं च सचेतनधर्मः तस्य निर्जीवे मञ्चे ग्रामे च अभावान् एवं च मञ्चस्य हसनं न सम्भवति ग्रामस्य पलायनं न सम्भवति इति कृत्वा मुख्यार्थस्य वाक्ये अन्वयाभावेन एवं च मुख्यार्थस्य नाम हसनस्य मञ्चे अन्वयाभावेन मंचस्थ जने ग्रामनिवासी जने च अर्थे लक्षणा भवति। एवं च मंच इति कथनेन मंचस्थः यः जनः सः हसति अथवा ते ये जनाः सन्ति ते हसन्ति इत्यर्थः। ग्रामः पलायितः नाम ग्रामे ये निवसन्ति जनाः ते सर्वेपि पलायिताः भवन्ति इत्यर्थः। एवं च तात्स्थ्यं निमित्तं नैमित्तिकम् इदं का। तथैव ताद्धर्म्यात् अपरं लक्षणायाः निमित्तं किं भवति तद्धर्म आश्रयेणापि लक्षणा भवति। यथा सिंहो माणवकः इति पूर्वमुदाहरणं दृष्टं केवलं निमित्तप्रकाराः अत्र अस्माभिः उच्यन्ते। ताद्धर्म्यात् नाम तस्य धर्मस्य ग्रहणं यत्र भवति एकस्य पदार्थस्य ग्रहणं यदा अपरत्र दृश्यते तदानीं लक्षणया तस्य प्रयोगः भवति। यथा सिंहो माणवकः गौर्वाहिकः इति। इदानीं माणवके सिंहस्य यः धर्मः कः धर्मः नाम शूरता रूपी यः धर्मः स धर्मः माणवकेपि अस्ति इति कृत्वा ताद्धर्म्यात् अत्र सिंहपदेन माणवकस्यापि ग्रहणम् अस्ति। एवं च अयं सिंहः आगच्छति नाम माणवकं दृष्ट्वा कदाचित् वयं ब्रूमः अयं सिंहः आगच्छति इति प्रयोगः कथं सङ्गच्छते नाम तस्मिन् माणवके सिंहस्य यः धर्मः सिंहस्य यः शौर्यादिगुणः धर्मः स धर्मः तस्मिन् माणवकेपि अस्ति इति कृत्वा ताद्धर्म्यात् तत्र तावत् माणवके सिंह इति प्रयोगः सम्भवति। तथैव गौर्वाहिकः वाहिकः इति अर्थे वाहिक नाम मन्दपुरुषः यः सः वाहिकः यथा गवी मन्दादिगुणाः सन्ति तादृशगुणसम्पन्नः अयं वाहिकः इति कृत्वा एवं च मन्द्यादिधर्मवत्वं यथा गवी वर्तते तथैव धर्मवत्वं वाहिकेपि अस्ति इति कृत्वा ताद्धर्म्यात् तावत् गौशब्दस्य वाहिकशब्दे तावत् गौः इति प्रयोगः सम्भवति। एवं च गां पाठय इति चेत् वाहिकं पाठय इति चेत् वाहिको नाम तत्र गौसदृशः इत्यत्र माणवकेन सह सिंहपदशक्यार्थ मृगेन्द्रस्य वाहिकेन सह गोपदशक्यार्थस्य अन्वयाभावेन यतोहि गां पाठयितुं न शक्यते इति कृत्वा गोपदशक्यार्थस्य अन्वयाभावेन ताद्धर्म्यात् तद्धर्मः अर्थात् गवीयः धर्मः मन्द्यादिगुणः अथवा सिंहे यः धर्मः शौर्यादिधर्मः तस्य सादृश्यात् तावत् तस्य साहचर्यात् तावत् वाहिकेपि तथा प्रयोगः माणवकेपि तथा प्रयोगः। ताद्धर्म्यात् सिंहपदस्य तत्सहजात शौर्यादिगुणे गोपदस्य तत्सहजात जाड्याद्यवगुणे अर्थे लक्षणा येन शौर्यादिगुणविशिष्टस्य माणवकस्य जाड्यादि अवगुणविशिष्टस्य वाहिकस्य च बोधः इति एवम् अभिप्रैति नागेशः। अपरं पञ्चनिमित्तानि तत्र सन्ति। अपरं तावत् निमित्तं सामीप्यमपि एकं निमित्तं। यथा गङ्गायां घोष इत्युक्ते गङ्गा नदीप्रवाहे जलप्रवाहे घोषनामकग्रामः स्थातुं न शक्नोति इति कृत्वा इदानीं गङ्गापदेन तत् समीपस्थितः यः तीरविशेषः सः अत्र तत्सामीप्यादेव अङ्गीक्रियते। एवं च गङ्गायां घोष इत्यत्र गङ्गापदशक्यार्थप्रवाहे घोषासम्भवात् मूले उच्यते नागेशेन गङ्गापदशक्यार्थप्रवाहे घोष असम्भवात् घोषनामकः ग्रामः न सम्भवति इति कृत्वा तस्य अन्वयाभावेन एवं च गङ्गायां घोष इत्यत्र उभयोः अन्वयाभावेन तत्समीपवर्तिनि तटे अर्थे लक्षणा तत्सामीप्यात् इति। तदनन्तरं तत्साहचर्यात् इति। तत्साहचर्यात् नाम तेन सह सहचरितत्वात् अपि लक्षणा अङ्गीक्रियते। नाम साहचर्यम् अपि एकं निमित्तं लक्षणायाः स्वीकार्य। यथा यष्टिः प्रवेशः इति।
यष्टिः प्रवेशय इति कथनेन यष्टि नाम यष्टिं प्रवेशयितुं न शक्यते। यष्टि नाम दण्डः इति इतः पूर्वम् अस्माभिः उक्तम्। एवञ्च यष्टिप्रवेशनेन किमपि प्रयोजनं नास्ति। एवञ्च यष्टिशब्देन यष्टिधारी पुरुषः एव अत्र लक्ष्यते। तत् कथम् इति चेत् तत् साहचर्यात्, यष्टिना साहचर्यं पुरुषस्यापि अस्ति इति कृत्वा यष्टिसाहचर्यात् तावत् यष्टिः प्रवेश इत्युक्ते यष्टिपदेन तावत् पुरुषस्यापि ग्रहणमस्ति। एवञ्च यष्टिधारिणं पुरुषं प्रवेशय इति उच्यते। तत्साहचर्यात् इत्यनेन उच्यते। तदेव मूले उच्यते यष्टिः प्रवेशय इत्यत्र यष्टिपदशक्यार्थदण्डस्य प्रवेशनकार्य असम्भवेन वाक्ये अन्वयाभावात् तत्साहचर्येण तद्धारि पुरुषे लक्षणा इति। अपरं तावत् पंचमं इदं निमित्तं इन्द्रार्थ तादर्थ्यात् इति, तदर्थं तादर्थ्यात् इति। तत्र यदर्थं यत् क्रियते तस्मिन् अर्थे तस्यापि प्रयोगः भवति। इन्द्रार्थः स्थूणा इन्द्रः इति। स्थूण नाम यज्ञे यः स्तम्भविशेषः सः स्थूण उच्यते। एवञ्च इन्द्रनिमित्तम् इन्द्रार्थम् अयं स्तम्भविशेषः निर्मितः। तस्य स्तम्भविशेषस्य नाम इन्द्रः इत्युच्यते। एवञ्च इन्द्रः स्तम्भविशेषे इन्द्रपदं कथं सङ्गच्छते इति चेत् इन्द्रार्थं निर्मितत्वात्, तादर्थ्यात्, तदर्थत्वात्, तन्निमित्तत्वात्, प्रयोजनत्वात् तत्र तावत् स्तम्भेपि इन्द्रशब्दस्य प्रयोगः। एवञ्च इन्द्रार्थः स्थूणा इन्द्रः, तादर्थ्यात् इन्द्रार्थः स्थूणा इन्द्र इत्यत्र। स्थूणपदशक्यार्थस्तम्भस्य इन्द्रपदेन सह अन्वयाभावात् तादर्थ्यान्निमित्तके अर्थे लक्षणा इति। एवं पंच निमित्तानि तावत् अस्यां लक्षणायाम् अङ्गीकृतानि सन्ति। तास्थ्यात्, ताद्धर्म्यात्, तत्साहचर्यात्, तत्सामीप्यात्, तादर्थ्यात् इति पंच निमित्तानि तत्र लक्षणायाः अङ्गीकृतानि। यान्यपि लक्षणायाः उदाहरणानि अस्माभिः दृश्यन्ते शास्त्रेषु लौकिकप्रयोगे, तत्र सर्वत्रापि इदं एषु पंचषु निमित्तेषु किञ्चिदपि निमित्तं तत्र अवश्यं भवति एव। एवञ्च अस्मिन् पाठे वयं लक्षणापदार्थः कः, तत्र नैयायिकानां कः आशयः लक्षणाविषये, लक्षणायाः भेदाः के, गौणी अनन्तरं शुद्धा, तदनन्तरं प्रकारान्तरेण सा लक्षणा पुनः जहत्स्वार्था अजहत्स्वार्था भेदेन द्विविधा इति उदाहरणपुरस्सरं प्रतिपाद्य ततः लक्षणायाः पंच निमित्तानि यानि सन्ति तानि निमित्तानि अत्र अस्माभिः उपस्थापितानि। अग्रे पुनः लक्षणायाः विषये मीमांसकानां कः आशयः, वैयाकरणाः तत्र किम् आमनन्ति इति अग्रे वयं पाठेषु वयं विचारयामः। एतावता इदं व्याख्यानम् अत्रैव समाप्तिम् एति। धन्यवादाः।